कामाय वयं कामेश्वरो वै श्रवणदधारो कुबेराय वै श्रवणाय महाराजाय नमः। ॐ विष्णु परमं सदा पश्यन्ति सूर्यः दिवे चक्षुरादौ करुणेकनाथं श्रीरघुनाथाधिपते वरेण्यं सूरेन्द्रवन्द्यं प्रणतोऽस्मि नित्यं। नानासुगन्धपुष्पाणि तथा काले भवानि च पुष्पाञ्जलि मया दत्त्वा महानं परमेश्वरः जानिकानि च पापानि जन्मजन्माकृतानि च तानि तानि प्रदक्ष्यन्ते प्रदक्षिणं पदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भव त्राहि मां पुण्डरीकाक्षो रक्ष रक्षो जनार्दनः। त्वमेव माता च पिता त्वमेव बन्धुः